श्री परमात्मने नमः अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसञ्जितम् यत्त्वयोक्तौ वचस्तेन मोहो यौ विगतो मम भवाप्ययौ हि भूतानाम् श्रुतौ विस्तरशोमया त्वत्तः कमलपद्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यतत्तत्त्वम् आत्मानम् परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरम् पुरुषोत्तम मन्यसे यदि तच्चक्यम् मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वम् दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि सहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतेनि च पश्यादित्यान्वसून् रुद्रान् अश्विनौ मरुतस्तता बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तम् जगत्कृत्स्नम् पश्याद्यसचराचरम् मम देहे गुडाकेश यान्य द्रष्टुमसी न तो मंश्यसे द्रष्टुमन स्वच्क्षुषा दिव्य ददा ते चक्षु संजय उवाच ये मु तजन महायोगे दर्शयामास पाठाय परमं रूपमईश्वरं अनेकवक्त्रनयनं अनेकाद्भुतदर्शनं अनेकदिव्याभरणं दिव्यानेकोद्यतायुधं दिव्यमाल्याम्बरधरं दिव्यगंधानूलेपनं सर्वाश्चर्यमयन्देवं अनंतो विश्वतो मुखं दिवि सूर्य सहस्रस्य भवेद्युगपदुत्तिता यदि भासदृषी सास्या भासस्तस्य महात्मनः तत्रै कस्तं जगत् कृष्णं अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः मा धनुजयः प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वाम् तथा भूतविशेषसङ्घान् ब्रह्माणमीषम् कमलासनस्थम् ऋषींश्च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रम् पश्यामि त्वाम् सर्वतोऽनन्तरूपम् नान्तन्न मध्यन्न पुनस्तवादिम् पश्यामि विश्वेश्वर विश्वरूप किरीटिनम् गदिनम् चक्रिणम् च तेजोराशिम् सर्वतो दीप्तिमन्तं पश्यामि त्वान् दुर्निरीक्ष्यम् समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमौ वेदितव्यम्

दवा पृथिव्योरीदम्तर हि व्यात दिश्च सृष्टअुत रूपमुग्रंथेद लोकत्रय प्रव्यतीत महात्म अमी हीशंती केचिभ प्राजल गृति स्वस्तीु महर्षि सिद्धस स्तुवन्ति त्वाम् स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्याः विश्वेष्विनौ मरुतश्चोस्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्घाः वीक्षन्ते विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्र महाबाहो बहुबाहो रूपादम बहुदरम बहुदंष्टाकराल दृष्ट्वा लोका प्रव्यतितास्तताह न बस्पृशन दीप्तमनेकवर्ण व्यानंदीप्त विशाल नेत्र दृष्ट्वा हिवां धृति नंदा शमं च विष्णो दंष्टाकला चे मुखा दृष्ट का काला न जाने न लभे च शर्मा प्रसीद देश जगन्नीवास अमीचि अमीचवान् धृतराष्ट्र सेल स भीष्मो द्रोणः सूतपुत्रस्थतासौ सः अस्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणाविशन्ति दंष्टाकरालानि भयानकानि केचिद्विलग्ना दशनन्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यथा नदीनां बहवोम्बुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामी नरलोकवीराः विशन्ति वक्त्राण्यभिविज्वलन्ति यथा प्रदीप्तं ज्वलनं पतंगाः विशन्ति नाशाय समृद्धवेगाः तथैव नाशाय विशन्ति लोकाः समृद्धवेगाः ले लिह्यसे ग्रसमान समंतात लोकान समग्रान वदने ज्वलद्भी तेजो भिरापूर्य जगत समग्रम भासस्तवो प्रतिपंति विष्णो <coughs> <coughs> आक्याहि मेको भवानु ग्ररूपह नमोस्तु ते देव वरप्रसीद विज्ञातु मिच्छामि भवंत न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि यो लोकक्षयकृत्प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः ऋतेऽपित्वान्न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनीकेषु योधाः तस्मात्त्वमुत्तिष्ठयशो लभस्व जित्वा शत्रुन बुंच्वा राज्यम समृद्धम मायाई वैते निहता पूर्वमेव निमित्त मात्रम भव सव्यसाचिन द्रोणं च भीष्मं च जयत्रथं तथा ज्ञानपि योधवीरान् मया हतास्त्वं मा व्यतिष्ठाः युद्धस्व सपत्नान् संजय उवाच ये तुवा वचन केशव सेताजलिर्वेपन किटी नमस्कृत भूय ये वाह कृष्ण सगद्गदम भीत प्रणम्य अर्जुन उवाच स्थाने हृषिकेश प्रकीत्या प्रकर्त जगत्प्रहृष्यनुरज्य चे रक्षां सिभीतानि दिशोद्रवन्ति सर्वे नमस्यन्ति च सिद्ध संघाः कस्मात् च गरीयसे ब्राह्मणोप्यादिकर्त्रे अनंत देवेश जगन्निवasa त्वमक्षरं सतसत् तत्परययत् त्वमादिदेव ह् त्वमस्य विश्वस्य परम्निधानम् वेत्तासि वेद्यम् च परम् च धाम त्वया ततौ विश्वमनन्तरूपा वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वम् प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्वः पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादतपृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्व अनन्तवीर्यामितविक्रमस्त्वम् सर्वम् समाप्नोषि ततोऽसि सर्वः सखेति मत्वा प्रस प्रसभैयदुक्तम् हे कृष्ण हे यादव हे सखेति अजाणतामहिमानन्तवेदम् मया प्रणयेन वापि यच्चापहासार्थमसत्कृतोऽसि विहारशयासनभोजनेषु एको तवाप्यच्युत तत्समक्षम् तत्क्षामये त्वामहमप्रमेयम् पितासि लोकस्य चराचरस्य

अदृष्टपूर्व हृषिस्मी दृष्ट भय न प्रव्यति मनो मनोमे तदेव मे देवरूपं दूपीद देश जगन्नीवास किटिन गतिनचक्रहस्त इच्छा तां द्रष्टुम तथा तेन रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्री भगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमय विश्वमनंतमाद्यं यन्मे त्वदन्येन न दृष्टपूर्वं न वेदयज्ञाद्ययनैर्न दानैः न चक्रियाभिर्न तपो बिरुग्रयहि एवम रूपश्यक्य अहन्लोके दृष्टुत्वदन्नेन कुरुप्रवीर माते व्यथा माच विमूढभावः दृष्ट्वा रूपं गोरमे द्रुग्ममेदं व्यपेडभि प्रीतमनापुनस्तवं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनौ वासुदेवस्ततोक्त्वा स्वकम् रूपं दर्शयामास भूयः आश्वासमाय च भीतमेनम् भूत्वा पुनः सौम्यवपुर्महात्मा अर्जुन उवाच दृष्ट्वेदम् मानुषम् रूपं तव सौम्यञ्जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शनमिदम् रूपं दृष्टवाणसि यन्म देवा अप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहौ वेदैर्न तपसा न दानेन न चेजया शक्य दृष्टवान सीमा यथा भक्त्या त्वनन्यया शक्यः अहमेह विधो जुना ज्ञातं द्रष्टं च तत्वेन प्रवेष्टं च परंतप मत्कर्म कृण मत परमः मद्भक्त संगवर्जितः सर्वभूतेषु यस्समामेति पांडवा सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहंपापे्य मोक्षयिष्यामि माशुचः